श्री दुर्गा कवचम्। ओम अस्य श्री चंडी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अंगन्या सूक्तमातरो बीजं दिग्बन्ध देवतास्तत्त्वं श्री जगदम्बाप्रीत्यर्थे जपे विनियोगः। ओम नमः चण्डिकायै। ओम मार्कण्डेय उवाच ओम यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नौ दुर्गाः प्रकीर्तिता। उक्तानि नामानि ब्रह्मणैव महात्मना। अग्निनादह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भ्राताः शरणं गता न तेषां जायते किंचित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। एस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते। एत्वां स्मरन्ति देवेशि रक्षसि तान् संशय। प्रेतसंस्था चामुण्डा वाराही महिषासना ऐन्द्रियगस्समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं कीटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्तायुधानित्थं देवानां च हिताय वै। नमस्ते महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामेन्द्रे आग्नेयामग्निदेवता दक्षिणेवत वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां रक्ष कौवेरी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद् वैष्णवी तथा एयं दश दिशो रक्षेत् चामुण्डा सौवाहना ज्या मे जागृतः पातु ज्या मे ग्रदः स्थातु विजयास्नातु पृष्ठिता अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षे उमामूर्ध्नि व्यवस्थिता मालाधरे ललाटे च भ्रुवो रक्षे ह्यस्वने त्रिनेता च भूर्मध्ये यम घंटा च नासिके संख्यने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शांकरी नासिकायां सुगंधा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान्नक्षत कौमारी कंठदेशे तु चंडिका घंटिकां चित्रघंटा च महामाया च तालुके कामासी च बुकं रक्षेत् वाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा बहिकण्ठे
नलिकां नलकूबरी स्कन्दयोः खड्गनिरक्षेत् बाहुमे वज्रधारणे हस्तयोर्दण्डनिरक्षेत् अंबिका चाङ्गुलिस्तथा नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेन् कुलेश्वरी स्नौ रक्षेन् महालक्ष्मीर्मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा ऊतना कामिकामेढ्रं गुले महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जंगे महाबलार्प्रोक्ता सर्वकामप्रदायिनी गुलभयोर्नारसिंहे च पादौ चामितमेधसि पादाङ्गुली श्रीमयी रक्षेत् पादाधस्थलवासिनी नखान् दृष्टाकराले च केशार्चे मूर्धकेशिनी रोमकोपेशकोवेरे त्वच्चं भागेश्वरी तथा रक्तमज्जावसामासान् स्थितिमेधांसि पार्वती अनन्त्राणि कालात्रिश्य पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कविचूडामणिस्तथा ज्वालामुखेन गज्ज्वाला वेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष मे धर्मधारिणी प्राणापानो तथा व्यानं समानो दानमेव च वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्षचण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुपता रक्षेन् मार्गं सेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदच्छेतु भमात्मनः कवचेनावृतो नित्यं यत्र यत्रातिगच्छति तत्र तर्तार्थलाभस्य विजयः सर्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितां परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोके तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोकेष्वपराजितः जीवेत् वर्षशतं साग्रमपि मृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचरा चैव जलजा शूकपदेशिका सहजा कुलजा माला डाकनी शाकनी तथा अन्तरिक्षराघोरा डाकनिश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसबेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भुवैराग्यस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वात कवचं पुरा यावत् भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास कवचं पुण्यं
तच्छृणुष्व महामुने। प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नौ दुर्गाः प्रकीर्तिता। उक्तानि तानि नामानि ब्रह्मणैव महात्मना। अग्निनादह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भ्रयाताः शरणं गता न तेषां जायते किंचित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। एस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसि तान् संशय। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगस्समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढ़ा कौमारी सिकवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं कीटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्तायुधानित्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्रे आग्नेयामग्निदेवता दक्षिणेवत वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां रक्ष कौवेरी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद् वैष्णवी तथा एयं दश दिशो रक्षेत् चामुण्डा सौवाहना ज्या मे जागृतः पातु जया मे ग्रदः स्थातु विजयास्नातु पृष्ठिता अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षे उमामूर्ध्निव्यवस्थिता मालाधरे ललाटे च भ्रुवो रक्षे झस्वने त्रिनेता च भूर्मध्ये यम घंटा च नासिके संख्यने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासने कपोलो कालिका रक्षेत् कर्णमूले तु शांकरी नासिकायां सुगंधा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान्नक्षत कौमारी कंठदेशे तु चंडिका घंटिकां चित्रघंटा च महामाया च तालुके कामासी च बुकं रक्षेत् वाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा बहिकण्ठे नलिकां नलकूबरी स्कन्दयोः खड्गनी रक्षेत् बाहु मे वज्रधारणे हस्तयोर्दण्डनी रक्षेत् अंबिका चाङ्गुलिस्तथा नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेन् कुलेश्वरी स्नौ रक्षेन् महालक्ष्मीर्मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा ऊतना कामिकामेढ्रं गुले महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जंगे महाबलार्प्रोक्ता सर्वकामप्रदायिनी गुलभयोर्नारसिंहे च पादौ चामितमेधसि पादांगुली श्रीमयी रक्षेत् पादाधस्थलवासने नखान् दृष्टाकराले च
केशार्चैमूर्धकेशिनी रोमकोपेशकोवेरी त्वच्चं भागेश्वरी तथा रक्तमज्जावसामासान् स्थितिमेधांसि पार्वती अनन्त्राणि कालात्रिश्य वित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कविचूडामणिस्तथा ज्वालामुखेन गज्ज्वाला वेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष मे धर्मधारिणी प्राणापानो तथा व्यानं समानो दानमेव च वज्रहस्ता च मे रक्षे प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजमश्चैव रक्षेन्नारायणी सदा आयुरक्षत वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुभता रक्षेन् मार्गं सेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदच्छेतु भमात्मनः कवचेनावृतो नित्यं यत्र यत्रातिगच्छति तत्र तर्तार्थलाभस्य विजयः सर्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोके तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोकेष्वपराजितः जीवेत् वर्षशतं साग्रमपि मृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचरा चैव जलजा शूकपदेशिका सहजा कुलजा माला डाकनी शाकनी तथा अन्तरिक्षरा घोरा डाकनिश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसबेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानो नतिर्भुवैराग्यस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वात् कवचं पुरा यावद् भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नौ दुर्गाः प्रकीर्तिता उक्तानि नामानि ब्रह्मणैव महात्मना अग्निनादह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भ्रयाताः शरणं गता न तेषां जायते किञ्चित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि
एस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसि तान् संशयो। प्रेतसंस्था तु चामुण्डा वाराही महिषासन। ऐन्द्रियगस्समारूढा वैष्णवी गरुडासन। माहेश्वरी वृषारूढा कौमारी सिकवाहन। लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया। श्वेतरूपधरा देवी ईश्वरी वृषवाहन। ब्राह्मी हंसमारूढ़ा सर्वाभरणभूषिता। इत्येता मातरः सर्वा सर्वयोगसमन्विता। नानाभरणशोभाढ्या नानारत्नोपशोभिता। दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुला। शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं। कीटकं तोमरं चैव परशुं पाशमेव च। कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं। दैत्यानां देहनाशाय भक्तानामभयाय च। धारयन्तायुधानित्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे। महाबले महोत्साहे महाभय विनाशिनी। त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामेन्द्रे आग्नेयामग्निदेवता। दक्षिणेवत वाराही नैऋत्यां खड्गधारिणी। प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी। उदीच्यां रक्ष कौवेरी ऐशान्यां शूलधारिणी। ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद् वैष्णवी तथा। एयं दश दिशो रक्षेत् चामुण्डा सौवाहना। ज्या मे जाग्रतः पातु जया मे ग्रदः स्थातु। विजयास्नातु पृष्ठिता। अजिता वाम पार्श्वे तु दक्षिणे चापराजिता। शिखां उद्योतिनी रक्षे उमामूर्ध्निव्यवस्थिता। मालाधरे ललाटे च भ्रुवो रक्षे ह्यस्वने। त्रिनेता च भूर्मध्ये यमघण्टा च नासिके। शङ्खिने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी। कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे चामृतकला जिह्वायां च सरस्वती। दन्तान्नक्षत कौमारी कण्ठदेशे तु चण्डिका। घण्टिकां चित्रघण्टा च महामाया च तालुके। कामासि च बुकं रक्षेत् वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिकण्ठे नलिकां नलकूबरी। स्कन्धयोः खड्गनी रक्षेत् बाहु मे वज्रधारिणी। हस्तयोर्दण्डनी रक्षेत् अम्बिका चाङ्गुलिस्तथा। नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेन् कुलेश्वरी। स्नौ रक्षेन् महालक्ष्मीर्मनः शोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी। नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा। पूतना कामिकामेढ्रं गुरे महिषवाहिनी। कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी। जङ्गे महाबलार्प्रोक्ता सर्वकामप्रदायिनी। गुल्भयोर्नारसिंहे च पादौ चामितमेधसि। पादाङ्गुली श्रीमयी रक्षेत् पादाधस्थलवासिनी। नखान् दृष्टाकराले च केशार्चे मूर्धकेशिनी। रोमकोपेश कौबेरी त्वचं भागेश्वरी तथा। रक्तमज्जावसामासान् स्थितिमेधांसि पार्वती। अनन्त्राणि कालात्रिश्च पित्तं च मुकुटेश्वरी। पद्मावती पद्मकोशे कवे चूडामणिस्तथा। ज्वालामुखेन गज्ज्वाला वेद्या सर्वसन्धिषु। शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा। अहङ्कारं मनोबुद्धिं रक्ष मे धर्मधारिणी। प्राणापानौ तथा व्यानं समानो दानमेव च। वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना। रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी। सत्त्वं रजमश्चैव रक्षेन्नारायणी सदा।
आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पंथानां सुभता रक्षेन् मार्गं सेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदच्छेतु भमात्मनः कवचेनावृतो नित्यं यत्र यत्रातिगच्छति तत्र तर्तार्थलाभस्य विजयः सर्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं साग्रमपि मृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचरा चैव जलजा शूकपदेशिका सहजा कुलजा माला डाकनी शाकनी तथा आन्तरिश्चरा घोरा डाकनिश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसबेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानो नतिर्भुवैराग्यस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वात् कवचं पुरा यावद् भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नौ दुर्गाः प्रकीर्तिता उक्तानि नामानि ब्रह्मणैव महात्मना अग्निनादह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भ्रयाताः शरणं गता न तेषां जायते किञ्चित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि एस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसि तान् संशयो प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगस्समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुला
शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं कीटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्तायुधानित्थं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्रे आग्नेयामग्निदेवता दक्षिणेवत वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां रक्ष कौवेरी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद् वैष्णवी तथा एयं दश दिशो रक्षेत् चामुण्डा सौवाहना ज्या मे जाग्रतः पातु जया मे ग्रदः स्थातु विजयास्नातु पृष्ठिता अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखां उद्योतिनी रक्षे उमामूर्ध्निव्यवस्थिता मालाधरे ललाटे च भ्रुवो रक्षे ह्यस्वने त्रिनेता च भूर्मध्ये यमघण्टा च नासिके शङ्खिने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान्नक्षत कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामासि च बुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा बहिकण्ठे नलिकां नलकूबरी स्कन्दयोः खड्गनी रक्षेत् बाहु मे वज्रधारिणी हस्तयोर्दण्डनी रक्षेत् अम्बिका चाङ्गुलिस्तथा नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेन् कुलेश्वरी स्नौ रक्षेन् महालक्ष्मीर्मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेढ्रं गुले महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जङ्गे महाबलार्प्रोक्ता सर्वकामप्रदायिनी गुल्भयोर्नारसिंहे च पादौ चामितमेधसि पादाङ्गुली श्रीमयी रक्षेत् पादाधस्थलवासिनी नखान् दृष्टाकराले च केशार्चे मूर्धकेशिनी रोमकोपेशकोवेरी त्वचं भागेश्वरी तथा रक्तमज्जावसामासान् स्थितिमेधांसि पार्वती अनन्त्राणि कालात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कविचूडामणिस्तथा ज्वालामुखेन गज्ज्वाला वेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मधारिणी प्राणापानो तथा व्यानं समानो दानमेव च वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजमश्चैव रक्षेन्नारायणी सदा आयुरक्षत वाराहि धर्मं रक्षत वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुभता रक्षेन् मार्गं सेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदच्छेतु भमात्मनः कवचेनावृतो नित्यं यत्र यत्रातिगच्छति तत्र तर्तार्थलाभस्य विजयः सर्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितां
परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोक्येतु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं साग्रमपि मृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचरा चैव जलजा शूकपदेशिका सहजा कुलजा माला डाकनी शाकनी तथा अन्तरिक्षरा घोरा डाकनिश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसबेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भुवैराग्यस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वात् कवचं पुरा यावद् भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः लभते परमं रूपं शिवेन सह मोदते। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नौ दुर्गाः प्रकीर्तिता। उक्तानि नामानि ब्रह्मणैव महात्मना। अग्निनादह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भ्रयाताः शरणं गता न तेषां जायते किञ्चित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। एस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसि तान् संशयो। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगस्समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं कीटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्तायुधानित्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामेन्द्रे आग्नेयामग्निदेवता दक्षिणेवत वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां रक्ष कौवेरी
ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद् वैष्णवी तथा एयं दश दिशो रक्षेत् चामुण्डा शववाहना या मे जाग्रतः पातु जया मे ग्रदः स्थातु विजयास्नातु पृष्ठिता अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखाम् उद्योतिनी रक्षे उमामूर्ध्निव्यवस्थिता मालाधरे ललाटे च भ्रुवो रक्षे ह्यस्वने त्रिनेता च भूर्मध्ये यम घंटा च नासिके संख्यने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासने कपोलो कालिका रक्षेत् कर्णमूले तु सांकरे नासिकायां सुगंधा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान्नक्षत कौमारे कंठदेशे तु चंडिका घंटिकां चित्रघंटा च महामाया च तालुके कामासि च बुकं रक्षेत् वाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा बहिकण्ठे नलिकां नलकूबरे स्कन्दयोः खड्गनी रक्षेत् बाहु मे वज्रधारणे हस्तयोर्दण्डनी रक्षेत् अंबिका चाङ्गुलिस्तथा नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेन् कुलेश्वरी स्नौ रक्षेन् महालक्ष्मीर्मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेढ्रं गुले महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जंगे महाबलार्प्रोक्ता सर्वकामप्रदायिनी गुलभयोर्नारसिंहे च पादौ चामितमेधसि पादांगुली श्रीमयी रक्षेत् पादाधस्थलवासने नखान् दृष्टाकराले च केशार्चे मूर्धकेशिनी रोमकोपेशकोवेरे त्वचं भागेश्वरी तथा रक्तमज्जावसामासान् स्थितिमेधांसि पार्वती अनन्त्राणि कालात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कविचूडामणिस्तथा ज्वालामुखेन गज्ज्वाला वेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष मे धर्मधारिणी प्राणापानो तथा व्यानं समानो दानमेव च वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजमश्चैव रक्षेन्नारायणी सदा आयुरक्षत वाराही धर्मं रक्षत वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुभता रक्षेन् मार्गं सेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदच्छेतु भमात्मनः कवचेनावृतो नित्यं यत्र यत्रातिगच्छति तत्र तर्तार्थलाभस्य विजयः सर्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोके तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोकेष्वपराजितः जीवेत् वर्षशतं साग्रमपि मृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचरा चैव
जलजासूकपदेशिका सहजा कुलजामाला डाकनिशाकनी तथा अंतरिक्षराघूरा डाकनिश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसबेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोन्नतिर्भुवैराग्यस्तेजोवृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वात् कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायाप्रसादतः लभते परमं रूपं शिवेन सह मोदते। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यासकवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नौ दुर्गाः प्रकीर्तिता। उक्तानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भ्रयाताः शरणं गता न तेषां जायते किञ्चित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि एस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसि तान् संशय प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगस्समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढ़ा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं कीटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्तायुधानित्थं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्रे आग्नेयामग्निदेवता दक्षिणेवत वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां रक्ष कौवेरी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद् वैष्णवी तथा एयं दश दिशो रक्षेत् चामुण्डा सौवाहना ज्या मे जाग्रतः पातु जया मे ग्रतः स्थातु विजयास्नातु पृष्ठिता अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखां उद्योतिनी रक्षे उमामूर्ध्निव्यवस्थिता मालाधरे ललाटे च भ्रुवो रक्षे ह्यस्वने त्रिनेता च भूर्मध्ये यमघण्टा च नासिके शङ्खिने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च
उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान्नक्षतकौमारी कंठदेशे तु चंडिका घंटिकां चित्रघंटा च महामाया च तालुके कामासि च बुकं रक्षेत् वाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा बहिकण्ठे नलिकां नलकूबरी स्कन्दयोः खड्गनिरक्षेत् बाहु मे वज्रधारणे हस्तयोर्दण्डनिरक्षेत् अंबिका चाङ्गुलिस्तथा नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेन् कुलेश्वरी स्नौ रक्षेन् महालक्ष्मीर्मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेढ्रं गुले महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जंगे महाबलार्प्रोक्ता सर्वकामप्रदायिनी गुलभयोर्नारसिंहे च पादौ चामितमेधसि पादांगुली श्रीमयी रक्षेत् पादाधस्थलवासिनी नखान् दृष्टाकराले च केशार्चैमूर्धकेशिनी रोमकोपेशकोवेरे त्वचं भागेश्वरी तथा रक्तमज्जावसामासान् स्थितिमेधांसि पार्वती अनन्त्राणि कालात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कवे चूडामणिस्तथा ज्वालामुखेन गज्ज्वाला वेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष मे धर्मधारिणी प्राणापानौ तथा व्यानं समानो दानमेव च वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजमश्चैव रक्षेन्नारायणी सदा आयुरक्षत वाराही धर्मं रक्षत वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुपता रक्षेन् मार्गं सेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदच्छेतु भमात्मनः कवचेनावृतो नित्यं यत्र यत्रातिगच्छति तत्र तर्तार्थलाभस्य विजयः सर्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोक्ये तु भवेत्पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं साग्रमपि मृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचरा चैव जलजा शूकपदेशिका सहजा कुलजा माला डाकनी शाकनी तथा अन्तरिक्षरा घोरा डाकनिश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसबेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भुवैराग्यस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वात् कवचं पुरा यावद् भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं
महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यासकवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्रेति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नौ दुर्गाः प्रकीर्तिता। उक्तानि तानि नामानि ब्रह्मणैव महात्मना। अग्निनादह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भ्राताः शरणं गता न तेषां जायते किञ्चित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। एस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते। ये त्वां स्मरन्ति देवेशि रक्षसि तान् संशय। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगस्समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंसमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं कीटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्तायुधानित्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामेन्द्रे आग्नेयामग्निदेवता दक्षिणेवत वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारिणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां रक्ष कौवेरी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद् वैष्णवी तथा एयं दशदिशो रक्षेत् चामुण्डा सौवाहना ज्या मे जाग्रतः पातु जया मे ग्रतः स्थातु विजयास्नातु पृष्ठिता अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखां उद्योतिनी रक्षे उमामूर्ध्निव्यवस्थिता मालाधरे ललाटे च भ्रुवो रक्षे ह्यस्वने त्रिनेता च भूर्मध्ये यमघण्टा च नासिके शङ्खिने चक्षुषोर्मध्ये श्रोतयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान्नक्षत कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामासि च बुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिकण्ठे नलिकां नलकूबरी स्कन्दयोः खड्गनी रक्षेत् बाहु मे वज्रधारिणी हस्तयोर्दण्डनी रक्षेत् अम्बिका चाङ्गुलिस्तथा नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेन् कुलेश्वरी स्नौ रक्षेन् महालक्ष्मीर्मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी
नाभो च कामनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिकामेड्रं गुरे महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जंगे महाबलार्प्रोक्ता सर्वकामप्रदायिनी गुलभयोर्नारसिंहे च पादौ चामित मेधसी पादांगुली श्रीमयी रक्षेत् पादाधस्थलवासिनी नखान् दृष्टाकराले च केशार्चे मूर्धकेशिनी रोमकोपेश कौबेरी त्वच्चं भागेश्वरी तथा रक्तमज्जावसामासान् स्थितिमेधांसि पार्वती अनंत्राणि कालात्रिश्च वित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कवे चूडामणिस्तथा ज्वालामुखेन गज्ज्वाला वेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष मे धर्मधारिणी प्राणापानो तथा व्यानं समानो दानमेव च वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजमश्चैव रक्षेन्नारायणी सदा आयुरक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुभता रक्षेन् मार्गं सेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदच्छेतु भमात्मनः कवचेनावृतो नित्यं यत्र यत्रातिगच्छति तत्र तर्तार्थलाभस्य विजयः सर्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः त्रैलोक्ये तु भवेत्पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेत् वर्षशतं साग्रमपि मृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूटा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषाम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचरा चैव जलजा शोकपदेशिका सहजा कुलजा माला डाकनी शाकनी तथा आन्तरिश्चरा घोरा डाकनिश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भुवैराग्यस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वात् कवचं पुरा यावद् भूमण्डलं धत्ते सशैलवनकाननं तावत्तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रकी देहान्ते परमं स्थानं यस्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते।